श्री हु भट स्वाहा। ओम ह्रीं श्री गो गोरक्षु भट स्वाहा। ओम ह्रीं श्री गो गोरक्ष निरंजन नाथ नेहु भट। प्राणायाम परायण यज्ञनाथो यज्ञरूपो नित्यानंदो महायते नियतात्मा महावीर्यो द्युतिमान धृतिमान वशे सिद्धनाथो वृद्धनाथो वृद्धो वृद्ध गति प्रिय खेचर खेचराध्यक्षो विद्यानंदो गणाधिप विद्यापतिर्मंत्रनाथो ध्याननाथो धनाधिप सर्वाराध्य पूर्णनाथो द्युतिनाथो द्युतिप्रिय सृष्टिकर्ता सृष्टिधर्ता जगत प्रलयकारक भैरवो भैरवाकारो भयहर्ता भवापः सृष्टिनाथ स्थितेर्नाथो विश्वाराध्यो महामतिः दिव्यनाथो दिशानाथो दिव्यभोग समन्वितः अव्यक्तो वासुदेवश्च शतमूर्तिः शताननः पूर्णनाथः कान्तिनाथो सर्वेषां हृदयस्थितः अङ्गनाथो रङ्गनाथो मङ्गलो मङ्गलेश्वरः अम्बासेवी धैर्यनाथो वपुर्गोप्ता गुहाशयः अकारो निधनो अमर्त्यो साधुरात्मपरायणः इकारस्त्विन्द्रनाथश्च यतिर्धन्यो धनेश्वरः उकार ऊकारो नित्यो मायानाथो महातपः एकारस्त्वेक ऐकार एकमूर्तिस्त्रिलोचनः ऋकारो लाकृतिर्लोक नाथो रेषुतमर्दनः लृकारो लृसुतो लाभो ललोक्तालकरो लल खवर्णः खर्वहस्तश्च खखनाथः खगेश्वरः गौरीनाथो गिरान्नाथो गर्गपूज्यो गणेश्वरः गन्नाथो गणनाथश्च गंगासेवी गुरुप्रियः चकारश्च पतिश्चन्द्रश्च चमचम शब्दश्च कृच्चरः चोरनाथो दण्डनाथो देवनाथः शिवाकृतिः चम्पानाथः सोमनाथो वृद्धिनाथो विभावसो चिरनाथः चारुरूपः कवेश कवितापतिः हृद्यनाथो विभानाथो विश्वव्यापी चराचरः चारुसिंहश्चारुनाथश्चित्रनाथश्चिरन्तपः शक्तिनाथो बुद्धिनाथश्चित्ता सर्वगुणाशय जयदेशो जयाधारो जयादाता सदा जय जपाधीशो जपाधारो जपदाता सदा जपः शङ्खनाथः शङ्खनादः शङ्खरूपो जनेश्वरः सोऽहं रूपश्च संसारे सुस्वरूपः सदा सुखी ओंकार इन्द्रनाथश्च इन्द्ररूपः शुभः सुदे जकारो जञ्जपकश्च झाकारो मृत्युजिन्मुनिः टङ्कारः टण्डनाथश्च टूकारो टोपतिष्ठरः ठकारो ठण्डनाथश्च ठन्नाथः ठमयश्च डमयो डमयो नित्यो दवाद्यो डमरो प्रिया वदप्रदाभयो भोगो भवो भीमो भयानकः दण्डधारे दण्डरूपो दण्डसिद्धो गुणाशय दण्डो दण्डमयो दम्यो दरूपो दमनो दमः णकारो नन्दनाथश्च बुधनाथो निरापदः नन्दी भक्तो नमस्कारो सर्वलोकप्रियो नरः थकारो थकारः स्तुत्यो जुता जिष्णुर्जितो गते थ सेवे थन्त शब्दश्च थवासे जित्वरो जय दानदो दान सिद्धो दः दयो देन प्रियो दमः अदीनो दिव्यरूपश्च दिव्यो दिव्यासनो द्युते दयालुर्दयितो दान्तो दूरो दूरेक्षणो दिनं दिव्यमाल्यो दिव्यभोगो दिव्यवस्त्रो दिवापतिः दकारो धनदाता च धनदो धर्मदो धन धनी धर्मधरो धीरो धराधीशो धराधर धीमान् श्रीमान् धरधरो द्वन्द्वनाथो धमोद्धर धर्मिष्ठो धार्मिको धुर्यो
धीरो धीरोगनाशनः सिद्धान्तकृत्तच्छुद्धमते शुद्ध शुद्धैकरः कृते अंधकार हरो हर्षो हर्षवान् हर्षित प्रजा पाण्डुनाथ पीतवर्णः पाण्डोः पन्नघाचनः प्रसन्नास्य प्रपन्नार्थे हर परम पावनः फङ्कारः फूकारः पाता फणीन्द्र फल संस्थिता फणिराजः फलाध्यक्षो फलदाता फले फल बम बम प्रियो बकारश्च वामनो वारुणो वरः वरदस्तु वराधीशो बालो बालप्रियो बलः वराहो वारुणीनाथो विद्वन् विद्वत्प्रियो बले भवानी पूजको भौमो भद्राकारो भवान्तकः भद्रप्रियो अर्भकानन्दो भवानी पतिसेवकः भवप्रियो भवाधीशो भवो भव्यो भयापः महादेव प्रियो मान्यो मननीयो महाशय महायोगी महाधीरो महासिद्धो महाशय मनोगम्यो मनस्वी च महामोदमयो मार्गप्रियो मार्गसेवी महात्मा मुदितोऽमलः मध्यनाथो महाकारो मकारो मखपूजितः मखो मखकरो मोहो मोहनाशो मरुत्प्रियः यकारो यज्ञकर्ता च यमो यागो यमप्रियः यशोधरो यशस्वी च यशोदाता यशः प्रियः नमस्कार प्रियो नाथो नरनाथो निरामयः नित्ययोगरतो नित्यो नन्दिनाथो नरोत्तमः रमणो रामनाथश्च रामभद्रो रमापते राम राम रवो राम रामो रामराधन तत्पर राजीव लोचनो रम्यो राघवेत्तारतीश्वरः राजधर्म प्रियो राजनीति तत्व विशारदः रञ्जको रणमूर्तिश्च राज्यभोगप्रदः प्रभो रमाप्रियो रमादाता रमाभाग्य विवर्धनः रक्तचन्दनलिप्ताङ्गो रक्तगन्धानुलेपनः रक्तवस्त्रविलासी च रक्तभक्तफलप्रदः अतीन्द्रियो विश्वयोने रमेयात्मा पुनर्वसु सत्यधर्मो बृहद्रूपो नैकरूपो महीधर अदृश्यो व्यक्तरूपश्च विश्वबाहो प्रतिष्ठितः अतुलो वरदस्तार परर्दिस्तु शुभेक्षणः हिरण्यगर्भः प्रणयो धर्मो धर्मविदुत्तमः वत्सलो वीरः सिंहः स्ववशो भूरि दक्षिणः गंगाधर गुरुर्गेयो गतरागो गतस्मयः सिद्धगीतः सिद्धकथो गुणपात्रो गुणाकर दृष्टः श्रुतो भवद्भूतः समबुद्धि समप्रभः महावायुर्महावीरो महाभूतस्तनुस्थितः नक्षत्रेशः सुधानाथो दवकल्पान्तभैरवः सुधन्वा सर्वदिग्द्रष्टा वाचस्पतिरयो निज शुभाङ्गा शेखरः श्रेयः सत्कीर्ति शाश्वतः स्थिरा विशोकः शोकः शान्तः कामपालः कलानिधि विशुद्धात्मा महायज्ञ ब्रह्मज्ञो ब्राह्मणः प्रियः पूर्णः पूर्णकरः स्तोता स्तुतिस्तव्यो मनोजवः ब्रह्मण्यो ब्राह्मणो ब्रह्म सद्भूते सत्पराक्रमः प्रकृतिः पुरुषो भोक्ता सुखदः शिशिरः समः सत्त्वं रजस्तमः सोमो सोमपः सौम्यदर्शनः त्रिगुणस्त्रिगुणातीतो त्रयी रूपस्त्रिलोकपः दक्षिणः पेशलः स्वास्यो दुर्गो दुःस्वप्ननाशनः जितमन्युर्गम्भीरात्मा प्राणभृत्व्यादिशो दिश मुकुटे कुण्डले दण्डे कटके कनकाङ्गदे अह संवत्सरः काल ज्ञापको व्यापकः कविः भूर्भुवः स्वः स्वरूपश्च आश्रमः क्षमणः क्षमो क्षमायुक्तो क्षयः क्षान्तः कृशस्थूलो निरन्तरः सर्वगः सर्ववित् सर्वः
सुरेशश्च सुरोत्तमः समात्मा संमितः सत्य सुपर्वा शुचिरच्युतः सर्वादेः शर्मकृच्छन्तो शरण्याय शरणार्तिः शुभलक्षणयुक्ताङ्गः शुभङ्गः शुभदर्शनः पावकः पावनो भूतो महाकालो महापः लिङ्गमूर्तिरलिङ्गात्मा लिङ्गालिङ्गात्मविग्रह कपालमालाभरणः कपाले विष्णुवल्लभः कालाधीशः कालकर्ता दुष्टावग्रह कारकः नाट्यकर्ता नटवरो नाट्यशास्त्रविशारदः अतिरागो रागहेतुर्वीतरागो विरागवित् वसन्ताकृद्वसन्तात्मा वसन्तेशो वसन्तदः जीवाध्यक्षो जीवरूप